नमो नमः। अद्य भवतां समेषां ज्योतिषशास्त्रानुरागिणां अस्यां ज्योतिर्गणितस्य ई पाठशालायां हार्दिकं स्वागतं अभिनंदनं च वर्तते। भूमित्राणि, अद्य वयं ग्रहलाघवस्य प्रथमे पत्रे तावत् पञ्चविंशतितमे पत्रे भूभाग्रहणयोः साधनम् इति विषयम् अवलम्ब्य किञ्चित् पठिष्यामः। तत्र जानन्ति भवन्तः यत् ज्योतिषगणिते ग्रहलाघवग्रन्थस्य वर्तते महत्वपूर्णं स्थानम्। करणपरम्परायां ग्रहलाघवं करणग्रन्थः वर्तते, अतः करणग्रन्थपरम्परायां ग्रहलाघवस्य वर्तते कश्चन वैशिष्ट्यविशेषः। ग्रहलाघवस्य रचयिता आचार्यगणेशदैवज्ञाः वर्तन्ते। तैः अस्मिन् ग्रन्थे सिद्धान्तविषयाणां सैद्धान्तिकविषयाणां सर्वेषां निवेशः गणितीयरीत्या कृतः। अतः ग्रहलाघवस्य ग्रहगणितपरम्परायां महन् महत्त्वं वर्तते। विषयेऽस्मिन् स्वयमेव कर्तृणा आदौ उक्तं यत् यद्यप्यकार्षुरुरवः करणानि धीराः तेषु ज्यका धनुरपास्य न सिद्धिरस्मात् ज्याचापकर्मरहितं सुलघुप्रकारं कर्तुं ग्रहप्रकरणं स्फुटमुद्यतोऽस्मि। अतः ग्रहलाघवे ज्याचापयोः पद्धतीं विहाय सरलतया गणितरीत्या ग्रहाणां ग्रहगणितादीनां साधनं वर्तते। अतः भूभाग्रहणयोः साधनम् इति विषयम् अवलम्ब्य अद्य वयं पठिष्यामः। भूमित्राणि, सन्ति अस्य पाठस्य कानिचन महत्त्वपूर्णानि उद्देश्यानि। तत्र अस्य पाठस्य उद्देश्यविषये यदि विचार्यन्ते तर्हि छात्राः इमं पाठं पठनेन भूभाग्याने दक्षाः भविष्यन्ति। भूभासाधनस्य गणितीयविधानं कीदृशम् अस्ति तद्विषयेऽपि तेषां ज्ञानं सम्यक् भविष्यति। ग्रहलाघवीयभूभासाधनस्य किं वैशिष्ट्यम् इत्यपि ज्ञानं तेषां भविष्यति। ग्रहणे भूभायाः कीदृशं प्रयोजनं वर्तते, किं तावत् तस्य महत्त्वम् अस्ति इत्यपि तेषां ज्ञानं भविष्यति। अतः अस्य पाठस्य महन्महत्त्वं वर्तते। भूमित्राणि, ज्योतिषशास्त्रे ग्रहणसाधनविषये ग्रहणे अस्माभिः भूभाज्ञानं क्रियते। जानन्ति भवन्तः ग्रहणं द्विविधं भवति, एकं सूर्यग्रहणम् अपरं चन्द्रग्रहणम्। सूर्यग्रहणे छाद्यः सूर्यः भवति, छादकः चन्द्रः भवति। चन्द्रग्रहणे च छाद्यः चन्द्रः भवति, छादिका भूभा भवति। अर्थात् यदा चन्द्रः स्वकक्षायां भ्रमन् तस्यां भूभायां प्रविशति तदानीं ग्रहणं भवति। अतः भूभापदस्य अर्थः भवति भूमेश्छाया। ज्योतिषशास्त्रे ग्रहाणयनान्तर्गते भूभायाः ज्ञानं क्रियते। सामान्यतया भूभा नाम भूमेश्छाया। तस्य उत्पत्तिः कथं भवति छायायाः तस्याः उत्पत्ति इति विचार्यते चेत् रविकिरणाभिमुखं गतस्य भूबिम्बस्य विरुद्धदिशि तमोमयी या छाया सा भूभा भवति। तत्र प्रकाशकस्य सूर्यबिम्बस्य भूबिम्बान् महत्वात् सा भूभा वृत्ताधारा सूचिरूपा भवति। अयं नियमः वर्तते यदि प्रकाशबिम्बः बिम्बं प्रकाशकबिम्बेन लघीयः वर्तते, लघुकायकः वर्तते, तर्हि तस्य छाया सूच्याकारा भवति। अतः भूबिम्बस्य सूर्यबिम्बस्य च उभयोः तुलनया अस्माभिः ज्ञायते यत् भूबिम्बं लघुतरम् अस्ति, अतः तस्याः छाया भूछाया तमोमयी भवति इति कृत्वा वृत्ताधारा सूचिरूपा या छाया सा छाया भूबिम्बान् महत्वात् सूचिरूपा भवति। अर्थात् वर्तुलाकारयोः रविभूबिम्बयोः समन्तात् कृतानां क्रमस्पर्शरेखानां योगेन भुवो विरुद्धदिशि तमोमयी वृत्ताधारा दीर्घा सूची समुत्पद्यते, सैव भूभा भवति। अयमेव भूभाज्ञानविषये सिद्धान्ते प्रतिपादितम् अस्ति। किञ्च अर्काग्नितेजोबिम्बानां किरणप्रसारमार्गे यदा कश्चित् पार्थिवपदार्थः अवरोधकरूपेण आयाति तदा तेन अवरुद्धकिरणास्तदग्रे गन्तुं समर्थाः न भवन्ति, येन तत्र प्रकाशाभावो भवति। प्रकाशाभाव एव
भा अर्थात छाया शब्देन अस्माभिः व्यवह्रियते। वस्तुतः सौरमंडले सूर्य एव सर्वेषां ग्रहाणां प्रकाशकः, अयं सूर्य एव तेजोवान् पिण्डः वर्तते, अन्ये ग्रहादयश्च सूर्य प्रभया प्रभावन्तः ज्योतिर्युक्ताश्च दृश्यन्ते। यथा आचार्य कमलाकरेण स्वग्रंथे सिद्धांत तत्व विवेके निरूपितं यत् तेजसां गोलकः सूर्यो ग्रहर्क्षाण्यम्बु गोलकाः प्रभावन्तो हि दृश्यन्ते सूर्य रश्मि प्रदीपिताः। अर्थात अस्मिन् ब्रह्मांडे एक एव सूर्य गोलः तेजसां गोलः, सर्वे अन्ये ग्रह गोलाः अम्बु गोलकाः अर्थात जल गोलकाः वर्तन्ते। प्रभावन्तो हि दृश्यन्ते अर्थात अन्ये ये ग्रहाः सन्ति ते सूर्य रश्मि प्रदीपिताः प्रभावन्तः एव दृश्यन्ते। अतस्तेषां ग्रहाणां यस्मिन् भागे यावति प्रदेशे सूर्यकिरणाः लगन्ति तावान् एव उज्ज्वलो दृश्यः, तदितरभागो अनुज्ज्वलः अदृश्यश्च भवति। चन्द्रग्रहणे सूर्यचन्द्रयोः मध्यवर्ती भूमिः भवति, अतः उपर्युक्तनियमानुसारेण भूबिम्बस्य अवरोधवशात् सूर्यात् विरुद्धदिशि षड्राश्यन्तरे प्रकाशाभावेन या छाया उत्पद्यते सैव भूवो भा भूभा इति भवति। प्रकाशक सूर्यबिम्बापेक्षया अवरोधकस्य भूबिम्बस्य लघुत्वात् सा भूभा रविभूबिम्बयोः समन्तात् कृताधारा सूच्याकारा दीर्घा चन्द्रकक्षाम् अतीत्य दूरगता च भवति। यथोक्तम् आचार्य भास्करेण विषयेऽस्मिन् यत् कथं तावद् भूभायाः उत्पत्तिः भवति, उक्तं तैः सिद्धान्तशिरोमणौ यद् भाग्नोः बिम्बपृथुत्वाद् अपृथु पृथिव्याः प्रभाहि सूच्यग्रा दीर्घतया शशिकक्षाम् अतीत्य दूरं बहिर्याता। स्वकक्षायां भ्रमन् चन्द्रः स्थितिवशात् अस्यां भूभायां स्वयमेव प्रविष्टः भवति, अतः प्रकाशकाभावात् अदृश्यः चन्द्रः भवति इति कृत्वा ग्रहणग्रस्तः जायते। ग्रहलाघवीरीत्या यदि चन्द्रभूभासाधनविषये अस्माभिः चन्द्रस्य बिम्बसाधने भूमेः भासाधनविषये यदि विचार्यते तर्हि आचार्येण ग्रहलाघवकारेण गणेशदैवज्ञेन प्रतिपादितं यत् व्यसुशरगतिष्वंशो दिग्युग् भवेत् वपुरुष्णगो रथसितरुचो बिम्बं भुक्तियुगाचलभाजिता तदपि हिमगोर्बिम्बं त्रिघ्नं निजेशलवान्वितं विवसु भवति क्ष्माभाबिम्बं किलाङ्गुलपूर्वकम्। अन्वयः विचार्यते अस्य तर्हि व्यसुशरगतिष्वंसः दिग्युग् उष्णगोः वपुः भवेत्, अथ सितरुचः भुक्तिः युगाचलभाजिता बिम्बं भवति तदपि हिमगोः बिम्बं त्रिघ्नं निजेशलवान्वितं तद् विवसु अङ्गुलपूर्वकं क्ष्माभाबिम्बं भवति। अत्र उष्णगोः इत्युक्ते रवेः व्यसुशरगतिष्वंशः पञ्चपञ्चाशतारहितायाः गतेः पञ्चांशः दिग्युग् अर्थात् दशयुक्तः वपुः इत्युक्ते सूर्यबिम्बस्य मानं भवति। अथ अनन्तरं युगाचलभाजितः अर्थात् चतुःसप्तभिर्हृता सिताः शीतलाः रुचयः किरणाः यस्य तस्य चन्द्रस्य भुक्तिः गतिः बिम्बं चन्द्रबिम्बं भवेत्, तदुक्तम् अपीति निश्चयार्थः। हिमगोः चन्द्रस्य बिम्बं वपुः त्रिभिर्गुणितं निजैकादशभागसहितम् अष्टभिर्हीनम् अङ्गुलपूर्वकम् अङ्गुलमुखं भूभायाः वपुः अर्थात् भूभामानं निश्चयेन समायाति। तत्र व्यसुसरगतिष्वंशः अर्थात् पञ्चपञ्चाशत् यस्याः सा असौ गतिः दशभिः युक्तः सूर्यस्य बिम्बं भवति। अथ अनन्तरं चन्द्रमसः गतिः चतुःसप्तभिर्भक्ताः बिम्बमानं भवेत्, तदपि चन्द्रमसः बिम्बं त्रिगुणितं निजैकादशांशयुतं तत् अष्टसंख्याविरहितं कर्तव्यं,
तदा अंगुलादिकं भूभाबिंबं भवति इति नियमः। अत्र विचारणीयः विषयः यद् भूभायाः निष्पत्तिः सूर्यवशात् भवति, अतः आदौ सूर्यबिंबस्य कियत् प्रमाणम् वर्तते, यतो हि प्रकाशकबिंबः सूर्य एव वर्तते बिंबं, प्रकाश्यमानबिंबं चंद्र वर्तते, अतः चंद्रस्य कृते चंद्रसाधनं सूर्यस्य कृते सूर्यबिंबसाधनं उभयोः विषयोः साधनं विधाय गणितरीत्या अस्य साधनं अस्माभिः कर्तुं शक्यते। यथा उदाहरणेन यदि अस्य चर्चा विधीयते तर्हि अस्माभिः सूर्यस्य स्पष्टगतिः एकषष्टिः कलात्मिका एकादश कलात्मिका गृह्यते, तदनन्तरं सूत्रानुसारेण ततः पञ्चपञ्चाशत् विशोधनेन तस्य यत् शोधितफलं समायाति तस्य पञ्चमांशः कलादिकं मानं भवति, तस्मिन् कलादिके माने दशसंख्या योजिते सति सूर्यस्य अङ्गुलादिबिम्बं समायाति, तदनन्तरं कल्प्यते यदि चन्द्रगतिकलाः अस्माभिः चतुर्विंशत्युत्तर अष्टशतपर्यन्तं लभ्यते तस्य भागदानेन अस्माभिः कलादिकम् अङ्गुलाच्चन्द्रबिम्बं लभ्यते। एमे त्रिसंख्यकगुणेन गुणितं फलम् अस्माभिः कलादिकं मानं प्राप्यते। अस्य एकादशांशः अस्माभिः त्रिकला द्विविकलाप्रमितं कलादिमानं समायाति, तत् मानं पूर्वे समागते माने योजनेन कलादिमानं अष्टसंख्याभिः विशोधनेन भूभाबिम्बं समायाति। इयं भूभा एव सिद्धान्तज्योतिषे अस्माभिः राहुपदेन वाच्य भवति। तत्र अस्मिन् विषये विविधानि पारिभाषिकपदानि अपि निरूपितानि सन्ति। तत्र यथा भूभा वर्तते, सामान्यतया भूभा नाम भूमेश्छाया अर्थात् रविकिरणाभिमुखं गतस्य भूबिम्बस्य विरुद्धदिशि तमोमय्या छाया सा भूभा। इयं भूभा एव राहुपदेन वाच्या भवति। सिद्धान्तशिरोमणुवाचार्येण उक्तं यत् राहुः कुभा मण्डलगः शशाङ्कः शशाङ्कगश्चादयतीन बिम्बं तमोमयः शम्भुवरप्रदानात् सर्वागमानामविरुद्धमेतत्। अतः भूभायाः महन्महत्त्वं। तदनन्तरं ग्रहणं, ग्रहणं प्रक्रिया वर्तते, यस्यां प्रक्रियायां कश्चन ग्राह्यपिण्डः किञ्चन ग्राह्यपिण्डं ग्राहकपिण्डं ग्रसति। अतः रविकिरणाभिमुखं गतस्य भूबिम्बस्य विरुद्धदिशि तमोमयी या छाया सा भूभा, किञ्च तया भूभया यः गृह्यते खलु स चन्द्रः, अतः ग्राह्यग्राहकयोः अन्तराभावत्वं ग्रहणं भवति। छाद्यः ग्रहणे एकः छाद्यः अपरः छादकः, यः ग्राह्यः स एव छाद्यः, अर्थात् ग्रहणे गृहीतुं योग्यः अथवा छादयितुं योग्यः असौ छाद्यः, ग्रहणे छादयति अथवा ग्रहणे छादयति असौ छादकः। चन्द्रग्रहणे चन्द्रस्य ग्रहणं चन्द्रग्रहणं, तस्य स्थितिः पूर्णिमायां शराभावे भवति। अतः एतेषां विविधानां पारिभाषिकपदानां चर्चा अस्मिन् पाठे पदे पदे समायाति। अतः यदि गणितीयरीत्या तस्य साधनविषये विचार्यते तर्हि सूर्यसिद्धान्ते तु स्पष्टतया प्रोक्तं भूभासाधनविषये यत् स्फुटेन्दुभुक्तिः भूव्यास गुणिता मध्ययोद्धृता लब्धं सूची महीव्यास स्फुटार्कश्रवणान्तरं, मध्येन्दुव्यासगुणितं मध्यार्कव्यासभाजितं विशोध्यलब्धं सूच्यां तु तमोलिप्तास्तु पूर्ववत्। अयं श्लोकः स्पष्टाधिकारे प्रतिपादितः वर्तते। तत्र स्फुटा स्पष्टा चन्द्रस्य गतिः भूव्यासप्रमाणेन गुणिता, भूव्यासमानम् अस्माभिः मध्यमाधिकारे प्राप्यते। तत्र प्रोक्तमस्य सिद्धान्ते योजनानि शतान्यष्टौ भूकर्णो द्विगुणानि तु तदवर्गतो दशगुणात् पदं भूपरिधिर्भवेत्। तत्र भूव्यासेन गुणिता चन्द्रस्य मध्या या गतिः तया उद्धृता अर्थात् भक्ता तदा लब्धं यत् सा सूचिसंज्ञा भवति। अथ महीव्यासस्फुटार्कश्रवणान्तरम् अर्थात् भूव्यासस्फुटार्कश्रवणस्य च यत् योजनात्मकम् अन्तरं तत् मध्यन्दुव्यासगुणितं, मध्यमो यश्चन्द्रबिम्बव्यासः सहाशीत्या चतुःशतं तेन गुणितं मध्यार्कव्यासेन भाजितं सार्धानि षट्सहस्राणि इत्यनेन भाजितं तदा यल्लब्धं तत्सूच्यां पूर्वसाधितायां विशोध्य
ऊनीकृत्य तमः अंधकारमयं योजनात्मकं भूछाया व्यासमानं अस्माकं पार्श्वे समायाति। ततः लिप्तास्तु अर्थात भूभाबिम्बस्य कलामानं तु पूर्ववत् तिथ्याप्ता मानलिप्तिकाः इत्यादिना अर्थात योजनात्मकं भूभाव्यासमानं पञ्चदशभक्तं कलात्मकं भूभाबिम्बं स्यात्। अतः यदि उपपत्ति विषये विचार्यते तहि रविकिरणाभिमुखं गतस्य भूबिम्बस्य विरुद्धदिशि तमोमयी याछाया सा भूभा भवति। तत्र प्रकाशकस्य सूर्यबिम्बस्य भूबिम्बान् महत्वात् सा भूभा वृत्ताधारसूचिरूपा भवति। अतः वर्तुलाकारयोः रविभूबिम्बयोः समन्तात् कृतानां क्रमस्पर्शरेखानां योगेन भुवो विरुद्धदिशि तमोमयी वृत्ताधारा दीर्घा सूची समुत्पद्यते सैव भूभा भवति। किंच गृह्णातीति ग्रहणम् इति व्युत्पत्त्या अनेन गृह्यते अनेन इति व्युत्पत्त्या कोऽपि ग्राहकः यदा कमपि ग्राह्यं वस्तु गृह्णाति तदा ग्रहणं भवति। स्वनग्नचक्षुषा दृश्यानुरोधेन भूसापेक्षग्रहणद्वयं भवति, सूर्यग्रहणं चन्द्रग्रहणं च। चन्द्रग्रहणे चन्द्रः छाद्यः भूभाबिम्बश्च छादकः, सूर्यग्रहणे सूर्यबिम्बः छाद्यः चन्द्रबिम्बश्च छादकः। अतः ग्राह्यग्राहकयोः परस्परं संयोगवशात् चन्द्रग्रहणं पूर्णिमायां शराभावे तथा सूर्यग्रहणं च अमायां शराभावे भवति। अत्र विचारणीयोऽयं विषयः यत् शराभावस्य कोऽर्थः, को नाम शरः, कथं शराभावत्वे ग्रहणं भवति। यदि एवं शराभावस्य गणना न क्रियते तर्हि प्रतिपूर्णान्ते प्रत्यमान्ते ग्रहणस्य स्थितिः सम्भवति। यतोहि प्रत्येकस्मिन् अमावस्याया प्रत्येकस्याः अमावस्यायाः अन्ते सूर्यचन्द्रयोः युतिः भवति, यतोहि दर्शः सूर्येन्दु सङ्गमः। किञ्च प्रत्येकस्मिन् पूर्णिमान्ते रविचन्द्रयोः अन्तरं षड्राशितुल्यं भवति। अतः शरस्य ज्ञानम् अस्माभिः तेदृशं कर्तव्यं यत् सम्पातस्थानात् विमण्डलक्रान्तिवृत्तयोः सम्पातस्थानात् उभयोः ग्राहकग्राहकयोः कियन्मितम् अन्तरं वर्तते। यतोहि यथा यथा शरस्य मानं न्यूनीकृतं भवति, अल्पं भवति, तथा तथा ग्रहणस्य सम्भावना वर्धते। अतः ग्रहणसाधने शरस्य ज्ञानम् अत्यावश्यकं भवति। अत एव गृहलाघवे तु इन्द्रालपांशाः सम्भवश्चेत् ग्रहस्य इत्यनेन स्वभुजांशः चतुर्दश अंशप्रमितः कल्पितः। सूर्यसिद्धान्ते एष भुजांशः एकादश अंशप्रमितः कल्पितः। अतः अस्माभिः सर्वे आदौ रविचन्द्रबिम्बव्यासस्य साधनाय उक्तं सूर्यसिद्धान्ते सार्धानि षट्सहस्राणि योजनानि विवस्वतः पिशकम्भो मण्डलस्येन्दोः सहासीत्या चतुःशतम्। अस्मिन् श्लोके सूर्यबिम्बस्य व्यासप्रमाणं पञ्चषष्टिशतं योजनानि, चन्द्रस्य मध्यमबिम्बव्यासप्रमाणम् अशीत्युत्तरचतुःशतयोजनानि भवन्ति। किञ्च सूक्ष्मभूभासाधनविषये प्रोक्तं यत् स्वकक्षायां भ्रमन् चन्द्रः स्थितिवशात् अस्यायां भूयां भूभायां प्रविष्टः सन् प्रकाशाभावात् अदृश्यः ग्रहणग्रस्तश्च भवति। अतः सर्वेष्वपि सिद्धान्तग्रहणग्रन्थेषु भूभानयनस्य प्रक्रिया समाना एव वर्तते, किञ्च सा प्रक्रिया विस्तारेण वर्णितापि वर्तते। यद्यपि तत्रोक्ताः सर्वेपि नियमाः सूक्ष्मासन्नाः, परन्तु कमलाकरभट्टमतं किञ्चित् सूक्ष्मतमं विद्यते। अतः कमलाकरभट्टस्य मतं यदि विचार्यते तर्हि तैः उक्तं यत् इनावनी व्यासवियोगखण्डं भुजोर्ककर्णः श्रवणश्च कोटिः, एतदनन्तरं तद्वर्गयोगान्तरमूलमेवं जात्यं हि भूभा नयनप्रसिद्ध्यै, कुखण्डनिघ्नः श्रवणो भुजाप्तः कुगर्भतः स्यात् क्षितिभाग्रदैर्घ्यं, कुखण्डकोट्योर्निहतिर्भुजाप्ता कुपृष्ठतः स्यात् क्षितिभाग्रपृष्ठम्। कुभाग्रदैर्घ्य क्षितिखण्डवर्गान्तरपदं वा क्षितिगर्भपृष्ठं क्षितिगाग्रपृष्ठं कोट्याहतं कर्णहृतं कुखण्डं लब्धं भवेद्भूसदृशप्रमाणं, कुखण्डशीतद्युतिकर्णवर्ग वियोगमूलं तदिहाद्यसंज्ञम् आद्योनितं तद्
क्षितिभाग्र पृष्ठम अंत्यम च तद भू सदृशेन निघ्नम कुभाग्र पृष्ठेन हृतम फलज्या स्याद्वांत्य संज्ञम तु भुजेन निघ्नम कर्णेन भक्तम ही फलज्यकैव स्याद्योजनैस्सा त्रिगुणेन निघ्नी भक्तेन्दु कर्णेन फलस्य चापम द्विघ्नम कुभाव्यास इहेन्दु गोले कक्षास्थलिप्ता मय चाप रूपः स्वग्राह्य लिप्ता मय पंक्ति संस्थः। इदावनी व्यास वियोग खंडम अर्थात भूभा साधने भू सूर्य बिंब व्यासार्धयोरंतरम भुजरूपम रविकर्णः कर्णरूपः कर्णभुजयोर वर्गांतर मूलम कोटिः भवति। भूव्यासार्धम रविकर्णेन संगुण्य भुजेन भाजिते सति भूभा दैर्घ्यम भवति। भूभा व्यासार्धम कोट्योर गुणफलम भुजेन तावत् विभज्य भूपृष्ठात् भूभाग्र पृष्ठम भवति। अथवा प्रकारांतरेण भूभा दैर्घ्य भूव्यासार्धयोर वर्गांतर मूलम भूभाग्र पृष्ठम भूव्यासार्धम कोट्या संगुण्य रविकर्णेन विभज्य फलम भू सदृशमान संज्ञकम् भूव्यासार्ध चंद्रकर्णयोः वर्गांतरमूलम् आद्यसंज्ञकम् आद्योनितम् भूभाग्रपृष्ठम् अन्त्यसंज्ञकम् अन्त्यसंज्ञम् भूसदृशमानेन संगुण्य भूभाग्रपृष्ठेन विभज्य फलज्या समायाति। प्रकारांतरेण अन्त्यसंज्ञम् भुजेन संगुण्य कर्णेन विभज्यापि फलज्या स्यात् इयम् फलज्या योजनात्मिका भवति। अतो अस्य कलाकरणार्थं फलज्या त्रिज्यया संगुण्या चंद्रकरणेन भाज्या तदा भूभा व्यासार्धज्या भवति। अस्याश्चापं कलादिकं भूभा व्यासार्धं द्विगुणितं व्यासार्धं च भूभा व्यासः भवति। चंद्रग्रहणे भूमिं परितो भ्रमन्तौ सूर्यचंद्रौ यदा षड्भान्तरितौ भवतः तदा सूर्यचंद्रयोर्मध्ये भूमिः आगच्छति येन सूर्यस्य प्रसरणशीलाः प्रकाशकिरणाः सूर्यात् अल्पपरिणामकेन भूपिण्डेन अवरुद्धा आकाशे अंधकाररूपं सूचीक्षेत्रम् उत्पादयन्ति। अत्र भूभाबिम्बः तमोरूपः राहुपदवाचकश्च वर्तते। एषा तमोरूपा सूची सूर्याद् विरुद्धदिशि षड्भान्तरे दीर्घतया चंद्रकक्षाम् अतीत्य दूरं याति। स्थितावस्यां स्वगत्या स्वकक्षायां भ्रमन् चंद्रः भूछायायां प्रविष्टः सन् स्वगतप्रकाशाभावात् अदृश्यः भवति। इदमेव चंद्रग्रहणस्य स्वरूपं वर्तते। इयम् उपर्युक्ता स्थितिस्तु पूर्णिमायामेव संभवति यतो हि पूर्णिमायाम एव सूर्यचंद्रयोः अंतरं षड्राशितुल्यं सूर्यस्य संपूर्णाः किरणाः चंद्रबिंबे लगन्ति इति कृत्वा चंद्रबिंबस्य संपूर्णं दर्शनं अस्माकं कृते संभाव्यते। किञ्च रविकिरणेन विरुद्धदिशि उत्पन्नायाः भूभायाः स्थिति अपि षड्राश्यन्तरे एव भवति। अतः चंद्रग्रहणं पूर्णिमायाम एव संभाव्यते। अत्र चंद्रः स्वयं भूभायां प्रविश्य अदृश्यः भवति। अतः चंद्रग्रहणम् एकः एककालावच्छेदेन सार्वदेशिकः भवति। अर्थात् यत्र यत्र रात्रिः वर्तते तत्र तत्र एकस्मिन्नेव काले चंद्रग्रहणस्य दर्शनं भूस्थैः जनैः कर्तुं शक्यते। यथा अस्मिन् क्षेत्रे पश्यन्तु भवन्तः अग्रे सूर्यबिम्बम् अस्ति मध्ये भूबिम्बं वर्तते तदनन्तरं पृष्ठे च चन्द्रबिम्बम् अस्ति अत्र रविबिम्बं र इ रविव्यासार्धं भू इत्युक्ते भूकेन्द्रं भ क च इति चन्द्रकक्षा भूभाव्यासः चन्द्रकर्णः भूकेन्द्रात् रविव्यासोपरि लम्बरूपः भूनातुल्यः रविकेन्द्रं भूबिम्बं भूव्यासार्धं भूभाव्यासार्धं रविकर्णः बिम्बद्वयेन उत्पन्ना सूची समानांतरा रेखा एते सर्वेपि विषयाः अत्र क्षेत्रे प्रतिपादिताः सन्ति। तत्र ग्रहणे महत्वपूर्णः विषयः भवति छाद्यछादकयोः निर्णयः ग्रासानयनञ्च। विषयेऽस्मिन् स्पष्टतया उक्तम् आचार्येण गृहलाघवकारेण यत् छादयत्यनकमिन्दुं विधुं भूमिभा छादकच्छाद्यमानैक्यखण्डं कुरु तच्छरोणं भवेत् छन्नमेतद्यदा ग्राह्यहीना अवशिष्टं तु खच्छन्नकम्। एकस्मिन्नेव श्लोके ग्राह्यग्राहकयोः निर्णयः विधत्तः। तत्र
शर्म ग्रास मानस्यापि साधरम विधत्तम। इंदुहु अर्कम छादयति भूमिभा विधुम छादयति छादक छाद्य मानैक्य खंडम कुरु तच्छरोणम छन्नम अर्थात ग्रस्तम भवति यदा तु एतद् ग्राह्यहीना वशिष्टकम भवति तरि खच्छन्नकम भवेत अर्थात ख ग्रासस्य स्थितिः जायते। अर्कः सूर्यः इंदुहु चंद्रः अर्थात सूर्यम चंद्र छादयति विधुम चंद्रम भूमि भूभा छादयति अतः छाद्य छादय के मानखंडम अर्थात छाद्य छादकयोः बिंबयोगदलम विधाय बाणहीनम तत छाद्य छादक बिंबैक्यार्थम ग्रास प्रमाणम भवेत तदनंतरम छाद्य बिंबरहित शेषम छन्नम खच्छन्नकम खग्रासमानम स्यात्। अतएव अस्मिन् प्रसंगे सर्वं तावत् सरलतया सिद्धांत शिरोमणौ आचार्य भास्करेण प्रोक्तम् यत् राहुः कुभा मण्डलगः शशांकः शशांककश्चादयति न बिम्बं तमोमयः शंभुवरप्रदानात् सर्वागमानामविरुद्धमेतत्। वस्तुतः छादयति यः स छादकः छादयितुं योग्यः स छाद्यः छादकश्च छाद्यश्च छादकच्छाद्यौ तयोर्बिम्बयोर्मानयोः ऐक्यं तस्य खण्डम् अर्धं कर्तव्यं चन्द्रग्रहणे छादिका भूभा छाद्यश्चन्द्रः तयोर्बिम्बयोगार्धं चन्द्रग्रहणे मानेकि खण्डं स्यात् रविग्रहणे छादकश्चन्द्रः छाद्यः रविः तयोः बिम्बयोगार्धे सूर्यग्रहणे मानैः खण्डं स्यात् तन्मानैक्यखण्डं शरेण ऊणं रहितं कार्यं यदवशिष्टं तच्छन्नमङ्गुलादिग्रासः स्यात् यदा मानैक्यखण्डात् शरो न शुध्यति तदा ग्रहणं नास्तीत्यर्थः अर्थात् एतच्छन्नं ग्राह्यबिम्बेन हीनं कृत्वा अवशिष्टं यत्खण्डं तत् खच्छन्नकं स्यात् तन्मितः खग्रासः भवति इति सिद्धान्तः। उदाहरणरीत्या अस्माभिः भूभायाः छादकमानं कल्पनीयं तदनन्तरं चन्द्रबिम्बस्य छाद्यमानस्य बिम्बमानं कल्पनीयम् उभयोः ऐक्यं विधाय छाद्य छादकयोः मानैक्यं कर्तव्यं तयोः मानयोगयोः योगेन तस्य अर्धं कर्तव्यम् अर्धं करणेन मानैक्यखण्डं यद्भवति तस्य मानैक्यखण्डस्य विधानं विधाय तत्र शरेण तस्य विहीनं कर्तव्यं शरेण विहीनितस्य मानैक्यखण्डस्य यच्छेषं भवति तस्माभिः ग्रासः लभ्यते ग्राह्यबिम्बेन यादृशं तावत् यावन्मितः ग्रसनं भवति तावान् ग्रासः भवति इति कृत्वा सूर्यसिद्धान्तरीत्या एव सर्वेषां ग्रहाणां छाद्यछादकविषयाणां निवेशः कृतः वर्तते। अत्र विचारणीयोऽयं विषयः यत् छाद्यछादकबिम्बयोः ग्रहणे चन्द्रग्रहणापेक्षया सूर्यग्रहणे नतिलम्बनयोः संस्कारः मुख्यतया विधीयते। सारांशतया इदं वक्तुं शक्यते यत् भूमेः छाया एव भूभा भवति चन्द्रग्रहणे अस्य महान् महत्त्वं यतोहि सूर्यबिम्बस्य भूबिम्बान् महत्त्वात् सा भूभा वृत्ताधाररूपी भवति प्रकाशाभाव एव छायापदेन विवह्रियते किञ्च चन्द्रग्रहणे इयं भूभा एव छादिका वर्तते वर्तुला वर्तुलयोः छाद्य छादकयोः समन्ताकृतानां स्पर्शरेखानां योगेन भुवो विरुद्ध दिशितमोमयी वृत्ताधारा दीर्घा सूचीया समुत्पद्यते सैव भूभा भवति। अतः ग्राह्य ग्राहकयोः परस्परं संयोगवशात् चन्द्रग्रहणं पूर्णिमायां शराभावे तथा सूर्यग्रहणम् अमायां शराभावे भवति इति कृत्वा भूभायाः महत्वपूर्णं स्थानं ग्रहगणितपरम्परायां वर्तते इत्युक्त्वैव विरम्यते पाठविस्तरात्। धन्यवादाः।